हरिः ॐ श्रीमहागणाधिपते नमः मम भक्त्रे सरस्वती तिष्ठतु हरिः ॐ यं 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 यक्षरूपं दश दशविदितं भूमिकम्पायमानं सं संहारमूर्तिं सिरमुकटाशेखरं चन्द्रबिम्बं धं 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 दीर्घकायं विकृतनखमुखं चोर्ध्वरोमं कराळं पं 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 पापनाशं प्रणमत प्रणमतसततं भैरवं क्षेत्रपालं रं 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 रक्तवर्णं कटिकटिततनुं तीक्ष्णधंश्राकराळं घं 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 घोषघोषं घघ घघ घ घटितं घर्जरं घोरनादं कं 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 कम्पालपानम् कम कम कं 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 कालपाशं द्रुकद्रुकदृकितं ज्वालितं कामदाहं तं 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 दिव्यदेहं प्रणमतसततं भैरवं क्षेत्रपालं लं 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 वं दं तं लललललललललललललललललललललललललललललललललललललललललललललललललललललललललललललललललललललितं दीर्घजिह्वाकराळं धूं दूं धूं धूम्रवण्णं स्फुटविकटमुखं भास्करं भीमरूपं रुं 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 रुण्डमालं रवितमनियतं ताम्रनेत्रं कराळं नं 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 नग् ग्नभूषं प्रणमतसततं भैरवं क्षेत्रपालं वं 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 वायुवेगं नतजनसधयं ब्रह्मसारं परन्तं कं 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 खड्गहस्तं त्रिभुवननिलयं भास्करं भीमरूपं चं चं, चं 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 चलित्वा चल चल चलचलचलित्वा चल, लितं भूमिचक्रम् मम् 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 मायिरूपं प्रणमतसततं भैरवं क्षेत्रपालं सं शङ्खहस्तं शशिखरधवळं मोक्षसम्पूर्णतेजं मम मम् मं मम महान्तं कुलमकुलकुलं मन्त्रगुप्तं सुनिच्छं यं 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 भूतनादं किलिकिलि किलितं भालकेलिप्रदानम् अं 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 अन्तरिक्षं प्रणमतसततं भैरवं क्षेत्रपालं खं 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 खड्गभेदं विषममृतमयं कालकालं कराळं क्षं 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 क्षिप्रवेगं दह दह दहनं तप्तसन्दीप्यमानं हौं हौं हौंकारनादं हौं, प्रकटितगहनं गर्जतैर्भूमिकम्पं वं वं वं, वं, वं वाललीलं प्रणमतसततं भैरवं क्षेत्रपालं सं, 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 सं सिद्धियोगं सकलगुणमुखं देवदेवं प्रसन्नं पं पं पं, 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 पं पद्मनाभं हरिहरमयनं चन्द्रसूर्य ग्निनेत्रम् ऐं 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 ऐश्वर्यनादं सततमभयहरं पूर्वदेवस्वरूपं रौं रौं रौं, रौं, रौं रौद्ररूपं सततं भैरवं क्षेत्रपालं हं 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 हंसयानं हसितकलहकम् मुक्तयोगाट्टहासं नं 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 नेत्ररूपं सिरमुकुटजटाभन्धन्धाग्रह भंद हस्तं धं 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 ठं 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 थं, ठङ्कारनादं थं, त्रिदिसलटलटं कामगर्वापहारं भुं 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 भूतनादं प्रणमत सततं भैरवं क्षेत्रपालम् इत्येनं कामयुक्तं प्रपटितनियतं भैरवस्याष्टकं यो निर्विघ्नं दुःखनासं सुरभयहरणं डाकिनी डाकिनीसाकिनीनां निनस्येद्धि व्याघ्रसर्पो but salili शून्यं सर्वानस्यन्ति दूरं विपदि इति भृशं चिन्तना सर्वसिद्धं भैरवस्याष्टकमिदं षण्मासं यः पटेन्नरः स याति परमं स्थानं यत्र देवो महेश्वरः सिन्धूरारुणगात्रं च सर्वजन्मविनिर्मितं मुकुटाग्रधरं देवं भैरवं प्रणमाम्यहं नमो भूतनादं नमो प्रेतनादं नमः कालं नमः रुद्रमालं नमः कालिकां प्रेमलोलं कराळं नमो भैरवं कासिकाक्षेत्रपालम् इति सीं ॐ नम शिवाय ॐ नम शिवाय